ॐ श्रौत्रार्हन्ति चणैर्गुणैर्महर्षिभिरहर्दिवं दोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उणादिषु द्वितीयं पादं पठन्तः स्मः। अस्य द्वितीयस्य पादस्य पञ्चमः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। तत्र सर्वादौ अस्माभिः सूत्रं पठितम् आप्नोतेर्ह्रस्वश्च इति। आपधातुः क्विप् इति प्रत्ययः भवति, धातोः ह्रस्वः च भवति। अप्पु इति शब्दतः नित्यबहुवचनान्तः जलार्थे साधितः। आपः अपः अद्भिः अद्भ्यः इत्यादीनि रूपाणि तत्र दृष्टानि। ततः परौ व्रजेः शः पदान्ते इति सूत्रं पठितम्। परिपूर्वकात् व्रजधातुः क्विप् इति प्रत्ययः भवति, धातोः दीर्घः पदान्तजकारस्य च शकारान्तादेशः भवति इति अर्थः पठितः। परिव्राट् परिव्राजौ इत्यादीनि रूपाणि दृष्टानि। तदनन्तरं हुवः श्लुवच्च इति अग्रिमं सूत्रं पठितम्। तत्र हुधातोः क्विप् इति प्रत्ययः भवति, अपि च श्लुवद्भावः च तस्य भवति। जुहूः इति रूपं साधितं, दीर्घोऽपि भवति धातोः। ततः अग्रे स्रुवः कः इति सूत्रं पठितम्। तत्र स्रुधातोः कप् प्रत्ययः भवति, ऊणादेशादिकं कृत्वा स्रुवः इति रूपं साधितं। तदनन्तरं सूत्रं पठितं चिक्च। स्रुधातुः चिक् प्रत्ययः अत्र कृतः। तत्र क इति भवति, कुत्वादिकं कृत्वा तत्र सृक् इति भवति। इकारः अपि अत्र उच्चारणार्थक एव भवति इति। स्रुवञ्च सृचञ्च समृद्धि इति तत्र पङ्क्तिः उदाहरणत्वेन उपस्थापिता। तदनन्तरं तनोतेरनश्चवः इति अग्रिमं सूत्रं पठितम्। तनोतेः चिक् प्रत्ययः अनः वशब्दादेशश्च भवति, त्वक् इति उदाहरणं साधितं। तदनन्तरं ग्लानुदिभ्यां डौः इति सूत्रं पठितं। ग्लै अपि च नुद् आभ्यां धातुभ्यां डौ इति प्रत्ययः भवति, ग्लौः नौः इति रूपद्वयं साधितं। तदनन्तरं चिरव्ययम् इति अग्रिमं सूत्रम् अस्माभिः पठितं। तत्र डौ प्रत्ययान्तः यदि च्विप् प्रत्ययान्तः भवति तदन्तस्य अव्ययसंज्ञा भवति। कृम्णजन्तः इति सिद्धे नियमार्थमिदम् उणादिप्रत्ययान्तश्च्यन्त एवेति इति तत्र उक्तं। ग्लौ करोति इति तत्र उदाहरणं दृष्टं। तदनन्तरं ह्रादेर्डैः इति अग्रिमं सूत्रं पठितं। तत्र रा धातोः डै इति प्रत्ययः भवति, रै इति शब्दः सिद्धः भवति। राः रायौ रायः इत्यादीनि रूपाणि च भवन्ति इति अस्माभिः पठितं। तदनन्तरं गमेर्डोः इति सूत्रं पठितं। तत्र गम् इति धातोः डो इति प्रत्ययः भवति। तत्र गो इति शब्दः साधितः। तत्र तस्य बहवः अर्थाः मूले उक्ताः दृष्टाः। गोर्णादित्ये बलीवर्दे किरणक्रतुभेदयोः स्त्री च स्याद्दिशिवः रत्यां भूमौ च सुरभावपि नृस्त्रयोः स्वर्गवज्राम्बुरश्मि दृग्बाणलोमसु। तदनन्तरं तत्र उक्तं बाहुलकाद्युतेरपि डोः द्यौः स्त्री स्वर्गान्तरिक्षयोः इति कोशः इति तत्र दृष्टं। ततः भ्रमेश्च डूः इति अग्रिमं सूत्रं पठितं। भ्रम अपि च गम् आभ्यां धातुभ्यां डू इति प्रत्ययः भवति।
ततः तत्र रूपद्वयम् अस्माभिः साधितं भ्रूः अग्रे गूः इति। ततः दमेर् डोसिः इति अग्रिमं सूत्रं पठितं। दम् धातोः डोस् इति प्रत्ययः भवति। दोः दोषौ इत्यादीनि रूपाणि तत्र पूर्वं शब्दाधिकारे पठितानि, तानि अत्र दृष्टानि। ततः पणेरिज्यादेश्च वः इति अग्रिमं सूत्रं पठितं। पणयः धातुः ततः इचि इति प्रत्ययः भवति। अपि च धातोः आद्यस्य वर्णस्य पकारस्य स्थाने वकारादेशोऽपि भवति। वणिक् इति रूपं साधितं। स्वार्थे अणि सति वाणिज इत्यपि, नाम प्रज्ञाद्यणि सति वाणिज इत्यपि रूपं भवति इति तत्र उक्तं। ततः वशेः कित् इति अग्रिमं सूत्रं पठितं। तत्र वशधातोः इति प्रत्ययः भवति, कितुद्भावश्च भवति, तस्मात् सम्प्रसारणं भवति। अतः उषिग् अग्नौ घृते च उषिग् इति रूपम् अत्र साधितम् अस्माभिः। तदनन्तरं भ्रिय ऊच्च इति सूत्रम् अग्रिमम् अस्माभिः पठितं। तत्र नाम भ्रिय इति धातोः इज् इति प्रत्ययः भवति। धातोः ऋकारस्य ऊकारादेशश्च भवति। भूरिक् इति रूपं साधितं भूम्यर्थे। ततः जसि सहोरुरिन् इति सूत्रं पठितं। तत्र जस अपि च सः आभ्यां धातुभ्याम् उरिन् इति प्रत्ययः भवति। तत्र जसुरिः सहुरिः इति रूपद्वयं साधितं। जसुरिः नाम वज्रं, सहुरिः अर्थात् पृथिवी इति पठितं। तदनन्तरं सूयुरुव्रुञोरुच् युच् इति अग्रिमं सूत्रं पठितं। सूयुरुव्रुञ आभ्याम् एभ्यः धातुभ्यः युच् इति प्रत्ययः भवति। सूत्रस्य अर्थः दृष्टः। सवनः, यवनः, रवणः, वर्णः इत्यादीनि रूपाणि तत्र साधितानि। ततः अशेरशच इति अग्रिमं सूत्रं पठितं। तत्र अशधातोः युच् इति प्रत्ययः भवति। धातोः स्थाने रस इति आदेशो भवति इति सूत्रस्य अर्थः पठितः। ततश्च रशना, काञ्ची, जिह्वा, वाची तु दन्त्यसकारवान्, नाम रसना इत्यपि भवति। तत् प्रकारान्तरेण सिद्ध्यति। नन्द्यादि युना सिद्ध्यति इति तत्र उक्तं व्याख्यादिषु। ततः उन्देर्नलोपश्च इति अग्रिमं सूत्रं पठितम्। उन्दधातोः युच् इति प्रत्ययः भवति। धातोः नकारस्य लोपश्च भवति। ओदनः इति रूपं तत्र साधितं। ततश्च गमेर्गश्च इति अग्रिमं सूत्रम् अस्माभिः पठितं। तत्र गम् धातोः युच् इति प्रत्ययः भवति। धातोः गकारान्तादेशश्च भवति इति अर्थः दृष्टः। गगनम् इति रूपं साधितं। तदनन्तरं बहुलमन्यत्रापि इति सूत्रं पठितं। अन्येभ्योऽपि धातुभ्यः युच् दृश्यते। स्यन्दनः, रोचना इत्यादि रूपाणि सिद्ध्यन्ति इति तत्र उक्तं। ततः रञ्जेः क्युन् इति अग्रिमं तत्र सूत्रं पठितं। रञ्ज इति धातोः क्युन् इति प्रत्ययः भवति। कित्वा तत्र धातोः नलोपः भवति। रजनम् इति रूपं साधितं। ततः भूसूधूभ्रश्चिभ्यः छन्दसि इति अग्रिमं सूत्रं पठितं। तत्र भूसूधूभ्रश्च एभ्यः धातुभ्यः क्युन् इति प्रत्ययः वेदे भवति इत्युक्तं। भुवनं सुवनः आदित्यः, धुवनो वह्निः, निधुवनं सुरतं, भृज्जनम् अम्बरीषम् इत्यादीनि उदाहरणानि तत्र दृष्टानि इति। एतावत् पर्यन्तः भागः अस्माभिः गते पाठे मूलमादाय पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। तत्र रञ्जेः क्युन्, रञ्जरागे अस्मात् क्युन् स्यात् रजनमिति कित्वान्नलोप इति भावः। ततः ल्युटितु रञ्जनम् इति भावः। रञ्जनं रक्तचन्दनम् इत्यमरः। भूसूधू भूसत्तायां, षूं प्राणिप्रसवे, धूयकम्पने, भ्रश्चपागे एभ्यः क्युन् स्यात्। भुवनमिति कित्वान्नगुणः ऊन् इति भावः। विष्टपं भुवनं जगत् इत्यमरः। एवं सुवन इत्यपि निधुवनमिति। मैथुनं निधुवनं रतम् इत्यमरः। भृच्चनमिति
क्युनः कित्वात् ग्रहिज्येति सम्प्रसारणं सस्यजष्ट्वेन दः दस्यश्चुत्वेन जः इति तत्र एतावन्तः विचाराः प्रवृत्ताः। एतावत् पर्यन्तं व्याख्याभागं वयं गते पाठे स्पृष्टवन्तः इति। उणादिषु द्वितीयस्य पादस्य अस्माकं क्रमे पञ्चमः पाठः सम्पन्नः अभूत्। अधुना तावत् उणादिषु द्वितीयस्य अस्य पादस्य अस्माकं क्रमे तत्र षष्ठः पाठः आरब्धः भवति। तत्र अधुना अस्माभिः अग्रिमं सूत्रं पठनीयं वर्तते। अग्रिमं सूत्रं भवति, व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। कृ पृ वृजि इति उक्त्वा वयं तत्र समग्रं सूत्रं पठित्वा अग्रे गमिष्यामः। मूले सूत्रं भवति कृ पृ वृजि मन्दि निधान्यः क्युः इति। तत्र मम टीकायां वृ एतस्मात् उपरि अनुस्वार इव दृश्यते। सः तत्र वस्तुतः टङ्कणदोषकारणात् जातः वर्तते, तथा नास्ति। अस्तु, आम्, तर्हि प्रकृते कृश्च नाम कृ पृ वृजि इत्यादिः प्रथमम् इत्यादि पदं यद् वर्तते तत् पञ्चम्यन्तं भवति। तत्र समाहारः वर्तते कृ इत्यादीनां धातूनां। क्युः इति तु प्रथमान्तं वर्तते। ये धातवः अत्र पठिताः वर्तन्ते तान् अर्थसहितान् पठन् अस्ति, कथयन् अस्ति व्याख्याता। कथयति कृ विक्षेपे पृ पालनपूर्णयोः वृजिवर्जने मदि स्तुतिमोदमदस्वप्नकान्तिगतिषु सम्यक् निपूर्वकडुधायधारणपोषणयोः एभ्यः क्यु प्रत्यय इत्यर्थः। एभ्यः धातुभ्यः क्यु इति प्रत्ययो भवति। समीचीनम्। तत्र सूत्रार्थः स्पष्टः इति कृत्वा मूले किमपि नोक्तं। प्रयोगाः क्रमशः उच्यमानाः सन्ति। उदाहरणानि इत्यर्थः। किरणः इत्यस्ति, कृ इति अस्ति, यु क्यु इत्यस्य यु इति भवति। इत्थं रपरत्वं नाम तत्र ऋत इद्धातोः इत्यनेन सूत्रेण इत्थं भवति, उरण्रपरः इति भवति। किर् अन किरण अणत्वम् अटकुवाङ्नम् इत्यनेन अणत्वे सति किरण इति रूपं सिद्धं भवति। विभक्तिकार्ये कृते किरणः इति रश्म्यर्थे प्रयुज्यते खलु। सम्यक्। ततः पृपालनपूर्णयोः इत्यस्मात् क्युनि पूर्ण इति। अत्र पृ इति अस्ति, तत्र पश्यन्तु किं कथयति, उदोष्ठ्यपूर्वस्य इत्युक्तम् अपि च उरण्रपरः इत्यपि स्मर्तव्यं। तर्हि ऋवर्णस्य स्थाने उदादेशः रपरसन् भवति। पुर अन पुरन अणत्वे च पुरण इति जायते। सम्यक्। पूर्णः समुद्रः भवति इति भावः। एवं किल। अग्रिमः धातुः भवति वृजि। वृजिवर्जने ईदिति वर्तते। वृजधातोः क्यु अनादेशः क्योः कित्वात् लघुपदगुणः न भवति, अतः वृजनं। कोऽर्थः अन्तरिक्षं। सम्यक्। तदनन्तरं मन्दि इति उक्तं खलु मूले। मदि स्तुतिमोदमदस्वप्नकान्तिगतिषु इति धातुः अस्ति, सः व्याख्यात्र पूर्वमुक्तः। अतः इदित्वान्नं भवति। क्यू प्रत्ययस्य यु इत्येतस्य स्थाने अनादेशः भवति। मन्द अनमन्दनं। कोऽर्थः स्तोत्रम् इति कथयति। अन्येपि अर्थाः भवितुमर्हन्ति, यतः बहुषु अर्थेषु अयं धातुः प्रयुज्यते। नि उपसर्गपूर्वकात् धा धातुः अग्रे पठितः अन्तिमः सूत्रे। नि धा क्यु अनादेशः। नि धा अन व्याख्याता कथयति
आतोलोप इति च इत्याल्लोपः निधनम् अग्रे कथयति निधनं कुलनाशयोः इत्यमरः मरणार्थे अपि भवति खलु तादृश एव अर्थः अत्र ईषत् भाति परन्तु कुलनाशयोः इति द्वित्वेन किं ज्ञायते नाम कुलार्थेपि वर्तते नाशार्थेपि वर्तते एवं खलु कुलस्य नाशौ तत्र का विवक्षा एतदर्थं तत्र कोशे तत्र प्रसङ्गः द्रष्टव्यः समग्रः श्लोकः द्रष्टव्यः अस्तु अग्रे अग्रिमं सूत्रं मूले व्याख्यायाञ्च दृश्यते धृषेर्धिष च संज्ञायाम् इत्यस्ति तत्र धृषेः इति पञ्चम्यन्तं भवति पञ्चमी विभक्तेः एकवचनान्तं भवति धिष इति प्रथमान्तं विधीयमानं च इति अव्ययं संज्ञायाम् इति तत्र सप्तम्यन्तं भवति तत्र कृ इत्यादि सूत्रात् क्युः इत्यनुवर्तते व्याख्याता कथयति निधृषा प्रागल्भ्ये अस्मात् क्युः सम्यक् धातोर्धिषादेशश्च इति सम्यक् लक्ष्यम् अस्ति धिषणः इति प्रयोगः तर्हि धिष ञदृशः इत्यस्य धृष इति अवशिष्यते क्यु प्रत्ययः अनादेशः धातोः धिष इति आदेशः धिष अन धिषन अतो गुण इत्यादिकं कृत्वा धिषन अणत्वं भवति अणत्वं भवति णत्वे सति धिषणः इति कोऽर्थः गुरुः इत्यर्थः तदेव कथयन्नस्ति अग्रे गीष्पतिर्धिषणो गुरुः इत्यमरः एवं खलु इति अत्र विशेषः धिषणाधीः स्त्रीलिङ्गे चेत् बुद्ध्यर्थे प्रयुज्यते बुद्धिर्मनीषा धिषणा इत्यमरः इत्युच्यते एवं खलु अग्रिमं सूत्रं व्याख्याता इङ्गितं करोति वर्तमाने मूलं पश्यामश्चेत् तत्र सूत्रं दृश्यते वर्तमाने पृषद्बृहन्महज्जगच्छत्रुवच्च इत्यस्ति वर्तमाने इति सप्तम्यन्तं भवति तत्र पृषद्महन्महज्जगच्छत्रुवत् प्रायः पृषद्वहन्महज्जगत् इति एकं पदं न द्वितीयं पदं समाहारद्वन्द्वोपेतमिति चिन्तयामि शत्रुवत् इति तृतीयं पदं अव्ययपदं च इति च अव्ययपदम् इति एवं पदच्छेदः द्वितीयपदे पृषद्बृहन्महज्जगत् इत्यत्र समाहारद्वन्द्वः अतः प्रथमाविभक्तेः एकवचनं भवति व्याख्याता कथयति पृषु सेचने बृह वृद्धौ महपूजायां पूजायम् इति जातमस्ति पूजायाम् इति कृतं गम्लुगतौ एभ्यः अतिप्रत्ययः इत्यर्थः तत्र निपातनम् अत्र वस्तुतः वर्तते नाम पृषत् बृहत् महत् जगत् इन सम्यक् जगत् इति एते कति सन्ति पृषत् बृहत् महत् चत्वारः सन्ति सम्यक् एते अतिप्रत्ययान्ताः शब्दाः निपात्यन्ते अपि च शत्रुवद्भावः अपि एतेषां भवति इति एवं खलु अत एव तत्र मूले उक्तं किम् अतिप्रत्ययान्ताः साक्षात् शत्रुप्रत्ययः अत्र न कल्प्यते अति इति प्रत्ययः कल्प्यते
तत्र अत् इति भवति अतिप्रत्ययान्तः। अपि च लक्ष्यानुरोधेन शत्रुवद्भावः अपि क्रियते येषां शब्दानां। तदेव कथयति व्याख्यातापि अग्रे शत्रुवच्चेति तेन उगित्वान् नुमिति भावः नाम अपेक्षितस्थले सत्सु निमित्तेषु नुम् भवति इति भावः। सम्यक्। तर्हि अग्रे कथयति व्याख्याता अतिप्रत्यये लघूपदगुणमाशङ्क्याः गुणाभाव इति मूले उक्तं खलु पृषुसेचने अति इति प्रत्ययः पृष अत् कथयति गुणाभावः पृषन्ति निपात्यते इति शेषः न निपातनकारणादेव अत्र गुणाभावः अवगन्तव्यः इति भावः। पृषत् पृषति पृषन्ति नाम शत्रुपदभावस्य प्रयोजनं तत्र नुमागमः भवति इति उक्तं खलु। अतः बहुवचनस्य रूपं कथयन्नस्ति। इतः पूर्वम् एकवचने अपि यत्र पृषत् इति रूपं ज्ञातव्यं, द्विवचने पृषति इति च रूपं ज्ञातव्यं। सम्यक्। अस्तु, अग्रे कथयति शत्रुवत्वातिदेशस्य फलप्रदर्शनायाः तदेव यद्मया उक्तं पृषन्ति इति सम्यक् भवतु। अग्रे बृहत् इति अस्ति। बृहवृद्धौ इति धातोः अतिप्रत्ययान्तः बृहत् इति भवति। अत्रापि बृहत् बृहति बृहन्ति इति भवितुम् अर्हति। यदि नपुंसकलिङ्गे प्रयुज्यते अयं शब्दः तर्हि महान् इत्यस्ति। तत्र महपूजायम् इत्येतस्मात् अतिप्रत्ययः शत्रुवद्भावश्च तत्र भवति प्रकृतसूत्रेण। अतः महत् इति जायते। तत्र स्वादिकार्ये कृते नुमादिकं सर्वं भवति महान् इति सिद्ध्यति। रूपसिद्धिः तु अस्माभिः पूर्वं विस्तरेण कृतैव अस्ति शब्दाधिकारे। व्याख्याता अग्रे कथयति गम् धातोः अतिप्रत्यये जगादेशे यतः कः शब्दः अग्रिमः जगत् इति अस्ति। तत्र गम् धातोः अतिप्रत्यये जगादेशे च जगदिति रूपं। गम धातोः जगादेशः अपि अत्र निपातनात् इति भावः। गमेर्जगादेशः जगत् इत्युक्तं मूले। तद्विषये एषा पङ्क्तिः व्याख्यात्रा उक्ता। ततः अग्रे कथयति लटः शतरितु महतीत्यादौ शपि आच्छिनद्योर्नुम् इति नुम् स्यात् इति। यदि लटं विधाय ततः शत्रुप्रत्ययः यदि क्रियेत तर्हि महती इत्यादिषु महन्ति यथा पठधातोः पठन्ति इति भवति खलु तद्वत् महन्ति इति अनिष्टं रूपं स्यात्। अतः अत्र साक्षात् शत्रुप्रत्ययः न विधीयते अतीति प्रत्ययः विधीयते। शत्रुवद्भावस्तु नुमादिनिमित्तः। तदेव कथयति अतिप्रत्यये तु तस्य आर्धधातुकतया नशपु इति भावः। कर्तृर्थे सार्वधातुके परत एव शप् भवति। शपि च सति अन्यत् तद् अनिष्टं रूपं स्यात् इति अनपेक्षितस्थले नुम् प्रवर्तेत इति भावः। अतः अतिप्रत्ययनिपातनम् अत्र उच्यते इति भावः। सम्यक्। इति एतावान् विशेषः अत्र सूत्रे भवति। अग्रे सूत्रं दृश्यते मूले व्याख्यायां च संश्चतृपद्वे हत्। तत्र संश्चतृपद्वे हत् इति प्रथमाविभक्तेः एकवचनान्तं भवति। संश्चत् च त्रिपत् च वेहत् च एतेषां समाहारद्वन्द्वः वर्तते प्रकृते। मूले कथयन्नेव अस्ति एते निपात्यन्ते एतेपि निपात्यन्ते इति भावः। व्याख्याता विषयम् इतोपि स्फुटीकुर्वन्नस्ति। चियचयने तृप प्रीणने हन हिंसागत्योः एते अतिप्रत्ययान्ता निपात्यन्ते इत्यर्थः। सम्यक्।
अग्रे कथयति ननु पूर्वसूत्रे एव पठितव्ये पृथक् पठनं व्यर्थम् इत्यतः। नाम पृथक्तया सूत्रं किमर्थं पठितम्? एतेपि अतिप्रत्ययान्ताः निपात्यमानाः सन्ति, अतः पूर्वस्मिन् सूत्रे एव पठितुं शक्यन्ते स्म खलु इति चेत् कथयति पृथक्करणमिति। मूले पश्यन्तु, पृथक्करणं शत्रुवद्भावनिवृत्त्यर्थम्। शत्रुवद्भावस्य निवृत्तिः यथा स्यात् तदर्थं प्रकृते पृथक्करणं कृतं वर्तते। अन्यथा पूर्वमपि पठितुं शक्यते स्म, परन्तु पूर्वमेव पठ्यते स्म चेत् शत्रुवद्भावः एषु प्राप्यते स्म यश्च नापेक्षितः। शत्रुवद्भावस्य च फलम् अस्माभिः पूर्वं दृष्टमेव। कथयति संश्चिदित्यत्राह इकारलोप इति। मूले संश्चिनोतेः सुडु इकारलोपश्च नाम निपात्यते इति भावः। समुपसर्गपूर्वकात् चिधातोः तत्र इकारस्य लोपश्च भवति। तर्हि चि अति संचि अत् इति स्थितिः खलु, इकारस्य लोपः। सुट् च भवति। संश् च अत् संश्चत् इति सिद्ध्यति। संश्चत् कुह कः इति कथयति तत्र मूले। तत्र कुहकः नाम अन्धकारः अथवा अज्ञानं, तदर्थे इदमुच्यते। सम्यक्। द्वितीयशब्दः तत्र त्रिपत् इति भवति खलु। कः धातुः तत्र उक्तः? त्रिपप्रीणने इति। त्रिपत् छत्रं। तर्हि अत्रापि अतिप्रत्ययान्ततया तद् गुणाभावः च निपात्यते। त्रिपत् इति सिद्ध्यति। कोऽर्थः? छत्रम् इति। अग्रे कथयति वेहदित्यत्राह इत ए इति। इत ए च तत्र मूले उक्तं खलु वि पूर्वकात् हन्ते ष्टिलोपः। एवं किल। तृतीयः धातुः व्याख्यात्रापि परिगणितः खलु, हनहिंसागत्योः। तर्हि वि उपसर्गपूर्वात् हन धातोः अत् टिलोपः नाम अन् इति लुप्यते। वि ह अत् इतः ए च नाम वि इत्येतस्य यः एकारः वर्तते तदेव व्याख्याता अपि कथयन्नस्ति विशब्दसम्बन्धिनः इकारस्य इत्यर्थः। अतः वे ह अत् वेहत् इति सिद्ध्यति। वेहद् गर्भोपघातिनी इत्यस्ति। गर्भस्य पातं यः करोति, वस्तुतः गोः कृते इदमुच्यते, गोविशेषाय इदमुच्यते। गर्भघातिनी गौः। पोटायुक्तिस्तोक इत्यादि सूत्रे आगच्छति खलु, वेहद्बष्कयणि इत्यादिकं तत्र पठ्यते खलु। तच्च सूत्रं पूर्वं पठितं वर्तते। शब्दः सः अधुना अत्र मूलतः अस्माभिः साधितः। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पश्यामः। व्याख्याता इङ्गितं करोति छन्दस्य इत्युक्त्वा। मूले पश्यामश्चेत् छन्दस्य सानज् शुज्रुभ्याम् इति अस्ति सूत्रम्। तत्र पदच्छेदं कुर्मश्चेत् छन्दसि इति सप्तम्यन्तं प्रथमं पदं भवति। छन्दस्य सानच् असानच् इति द्वितीयं पदं भवति। तृतीयं पदं शुज्रूभ्याम् इति। व्याख्याता कथयति सूत्रार्थं शुगतौ जृषवयोहानौ आभ्याम् असानच् प्रत्ययः इत्यर्थः। वस्तुतः जृष नास्ति खलु, जृ इत्येव अस्ति मूले। कथं षकारं लोपयति व्याख्याता इति द्रष्टव्यम्। जृ इत्यपि अस्ति खलु धातुः, वयो हान्यर्थक एव। सोऽपि अत्र
गृहीतुं सरलः एव खलु। अस्तु, अन्यथा जीर्भ्याम् इति वक्तव्यं स्यात् किमपि इति भाति पुनः। भवतु नाम आभ्याम् असानच् प्रत्ययः इत्यर्थः। शवसानः पन्थाः, तर्हि शुगतौ इति शु धातोः असानच् इति भवति, तस्य असान इति अवशिष्यते। धातोः गुणः ओकारस्य च अवादेशः, शव असान शवसान, नाम पन्था नाम मार्गः इति। पथः एव नामान्तरम् अथवा पथे एव शब्दान्तरमिदं व्यवह्रियते। शवसानः। जरसानः पुरुषः, वृद्धव्यक्तिः यः भवति, वृद्धः यः भवति जनः, तस्य कृते जरसान्। तर्हि जृ धातोः असानच्, जृ इत्यत्र यः ऋवर्णः अस्ति तस्य गुणः भवति सार्वधातुकारधातुकयोः अर् इति आगच्छति। जर् असान जरसान विभक्तिकार्ये कृते जरसानः इति सिद्ध्यति। सम्यक्। ततः अग्रे आम्, अग्रिमं सूत्रम्। अस्मिन् सूत्रे विशेषसम्पन्नः व्याख्याता इङ्गितं करोति। ऋञ्जिवृधि मूले पश्यामश्चेत् ऋञ्जिवृधिमन्दिसहिभ्यः कित् इति। ऋञ्जिवृधिमन्दिसहिभ्यः इति पञ्चम्यन्तं भवति, कित् इति प्रथमान्तं भवति। छन्दस्य सानच इत्यतः असानच इति अनुवर्तते। व्याख्याता सूत्रार्थं कथयति। ऋजिवृद्धौ वृद्धौ नैव ऋजिगतौ ऋधुवृद्धौ मदीहर्षे शहमर्षणे चत्वारः धातवः वर्तन्ते। एभ्यः असानच् प्रत्ययः कित् स्यात् इत्यर्थः। ततः उदाहरणम् एकमेकं पश्यामः। तत्र ऋजिधातोः तत्र मूले तु रिञ्जि नाम नुमास तत्र निर्देशः कृतः वर्तते। इदित् वर्तते खलु धातुः, अतः इदित्वान् नुम् भवति। अतः ऋञ्ज असान रिञ्जसान, कः अर्थः? मेघः इत्युक्तं मूले। मेघः इत्यर्थो भवति। सम्यक्। ततः वृधसानः पुरुषः। व्याख्याता किं कथयन्नस्ति? अर्तेर्गुणः इति प्रायः शब्दान्तरविषये उच्यमानमस्ति। पश्यामः। मूले अर्तेर्गुणः न, तत्तु अग्रिमं सूत्रमेव आरब्धं। व्याख्याता अत्र सूत्रार्थम् उक्त्वा किमपि नोक्तम्। अस्तु, वृद्धधातोः असानचि वृधसानः, यतः तस्य कित्वमपि विहितम् अस्ति खलु। कित्वविधानकारणात् गुणः न भवति वृधसानः, अपि च पूर्वं न लोपः तु न भवति अनिदिताम् इति निषेधकारणात्। अस्तु, तर्हि वृधसानः पुरुषः इति सिद्ध्यति। ततः मदीहर्षे, एवं खलु, तत्र नुं कथं मन्दसानः इत्यस्ति खलु। वस्तुतः मदीहर्षे इति न, मदि इत्यपि अस्ति खलु धातुः एकः, इदित्, सः धातुः अत्र ग्राह्यः। सम्यक्। अतः इदित्वान्नुम् अपेक्षितः एव। अतः मन्द असान मन्दसाना, कः अर्थः? अग्निः, जीवश्च, जीवः इत्यपि अर्थः भवति। शहमर्षणे शोपदेशः, सः धातोः असाने सति सहसानः इति। यज्ञः मयूरश्च, सहसानशब्दस्य अर्थः यज्ञः मयूरश्च इति भावः। अग्रिमं सूत्रं पश्यामः। व्याख्याता इङ्गितं करोति। अर्तेर्गुणः, मूले पश्यामः चेत् अर्तेर्गुणः शुट् च
अर्तेर्गुणः शुट् च इत्यस्ति। तत्र अर्तेः इति पञ्चम्यन्तं भवति, गुणः प्रथमान्तं, शुट् इति प्रथमान्तं, च इति च अव्ययं भवति। छन्दस्य सानचित्यतः असानचित्यनुवर्तते। व्याख्याता सूत्रार्थं कथयति। ऋगतौ अस्मात् असानच् प्रत्ययः धातुर्गुणः तस्य षूडागमश्च इत्यर्थः। प्रत्ययस्य षूडागमः भवति। सम्यक्। तर्हि ऋ असानच्, ऋ असान धातोः गुणः, अर् असान प्रत्ययस्य षुडागमः, शकारः तस्य अवशिष्यते। अर्ष असान अर्षसान इति रूपं सिद्धं भवति। अग्निः इति अर्थः भवति। सम्यक्। अग्रिमं सूत्रं पश्यामः। मूले व्याख्यायां च सूत्रं दृश्यते। सम्यानच् स्तुवः इति। प्रकृते समी इति सप्तम्यन्तम्, आनच् इति प्रथमान्तं, स्तुवः इति पञ्चम्यन्तं भवति। तत्र सूत्रार्थं कथयति व्याख्याता। समी उपपदे ष्टुयस्तुतौ इत्यस्मात् आनच् प्रत्यय इत्यर्थः। सम्यक्। गुणे अवादेशः। तर्हि का स्थितिः जाता? सं स्तु आन, आनचः आन अवशिष्यते। सं स्तो आन अवादेशः। सं स्तव आन संस्तवान इति मूले। संस्तवानो वाग्मी इत्युक्तं खलु। एवं खलु। वाग्मी इत्यत्र एकगकारः तु चिन्तनीयः। यथा वाचोऽग्मिनिः इति भवति खलु। अतः गकारद्वयेन भाव्यं भवतु। पश्यामि। एकगकारयुक्तानि रूपाणि अपि परन्तु लभ्यन्ते काव्यादिषु। अस्तु। अग्रे अग्रिमं सूत्रं प्रति व्याख्याता इङ्गितं करोति। युधि बुधि। मूले पश्यामश्चेत् सूत्रं भवति युधि बुधि दृशिभ्यः किच्च। युधि बुधि दृशिभ्यः इति पञ्चम्यन्तं, कित् इति प्रथमान्तं, च इति च अव्ययं भवति। तत्र व्याख्याता कथयति। अत्र अपि च सम्यानच् स्तुवः इत्यस्मात् आनच् इत्यपि अनुवर्तते। अत्र व्याख्याता कथयति। युधसम्प्रहारे बुधिर् अवबोधने दृशिरप्रेक्षणे त्रयः धातवः येभ्यः आनच् कित् स्यात् इत्यर्थः। येभ्यः आनच् भवति स च कित् भवति इति भावः। तर्हि युध धातोः आनचि सति युधान कित्वे सति गुणः न भवति, लघुपदगुणः न भवति इति भावः। सम्यक्। अपि च बुध धातोः आनचि बुधानः, दृशधातोः दृशानः इति इमानि रूपाणि भवन्ति। दृशानो लोकपालकः इति तत्र मूले उक्तम्। सम्यक् इति भवति। अग्रे इदानीं पश्यामः। व्याख्याता इङ्गितं करोति अग्रिमं सूत्रं प्रति। हुर्च्छेः सनो। मूले पश्यामश्चेत् हुर्च्छेः सनो लुक्छलोपश्च इत्यस्ति। हुर्च्छेः इति पञ्चम्यन्तं, सनः इति षष्ठ्यन्तं, लुक् इति प्रथमान्तं, छलोपश्च। छलोपः इति तत्र
प्रथमान्तं पदं भवति, च इति अव्ययं भवति। सनः इति षष्ठ्यन्तं भवति। एवम् अस्तु। सम्यानच् स्तुवः इत्यतः आनच् इत्यनुवर्तते। सूत्रार्थः द्रष्टव्यः। कथयति हुर्च्छाकौटिल्ये अस्मात् सन्नन्तात् आनच् स्यात्। सम्यक्। सनः लुक्, छलोपश्च छकारस्य नाम धातौ विद्यमानस्य छकारस्य लोपः भवति। सम्यक्। तर्हि प्रकृते हुर्च्छ नाम आदित्सः धातुः। हुर्च्छ इति धातोः कर्मणः समानकर्तृकादिच्छायां वा इत्यनेन तत्र सन् प्रत्ययः हूर्छितुम् इच्छति अथवा हूर्छितुम् अथवा कुटिलो वा भवितुम् इच्छति इत्येतस्मिन् अर्थे हूर्च्छधातोः सन् हूर्च्छस। सम्यक्। ततः सन्नन्तात् आनच् हूर्च्छस आन, सनः तु लुक् भवति, हूर्च्छ आन छलोपः हुर आन, परन्तु सनं निमित्तीकृत्य सनस्य लोपः एव कर्तव्यः। तर्हि तस्य विधानस्य प्रयोजनं किम् इति चेत् सनं निमित्तीकृत्य संज्ञोः इत्यादीनि कार्याणि भवन्ति इति भावः। संज्ञोः इत्यनेन द्वित्वम् अभ्यासकार्यम् इत्यादिकं हूर्च्छ हूर्च्छ हू हूर्च्छ जू हूर्च्छ झू हूर्च्छ जू हूर्च्छ एवं खलु। अतः छकारस्य लोपः कृतः जू हु ऋ आन जुहुरान। ततः णत्वे सति जुहुराण, ततः विभक्तिकार्ये कृते जुहुराणः इति रूपं सिद्धं भवति। जुहुराणश्चन्द्रमा एवं खलु इति विशिष्टः प्रयोगः। चन्द्रमार्थे व्याख्याता अपि कथयन्नस्ति अग्रे। जुहुराण इति प्रत्ययलक्षणेन सनमाश्रित्य द्वित्वम् एवम् एवं न च लुमता इति निषेधः। लुप्तप्रत्यये परतः तन्निमित्ताङ्गसंज्ञकस्य कार्यनेतिदर्थात् द्वित्वं तु न सन्नि परतः तन्निमित्ताङ्गसंज्ञस्य विधीयते अपि तु तदन्तस्य। केन? संज्ञोः इत्यनेन सन्नन्तस्य द्वित्वं विधीयते। सः भिन्नः विषयः यत् तत्र एकाचो द्वे प्रथमस्य इत्यादयः नियमाः उपतिष्ठन्ते। अस्तु। एते सर्वे विषयाः पूर्वं पठिताः वर्तन्ते। आम्। अग्रे तत्र सूत्रं भवति मूले व्याख्यायाञ्च श्वितेर्दश्च इत्यस्ति। तत्र श्वितेः इति पञ्चम्यन्तं भवति, दः इति प्रथमान्तं भवति, च इति तु अव्ययं भवति। प्रकृते तत्र हूर्च्छेः सनो लुक् छलोपश्च इत्यतः सनो लुक् इत्यनुवर्तते। सम्यानच् स्तुवः इत्यतः आनच् इति च अनुवर्तते। व्याख्याता कथयति श्वितावर्णे अस्मात् सन्नन्तात् आनच् सनो लुक्। अस्मात् सन्नन्तात् आनच् इति प्रत्ययः भवति, सनः च लुक् भवति, तकारस्य दकारश्च एवं खलु। शिश्विदान इति उदाहरणं वर्तते। पूर्वद्वित्वं। सम्यक्। कः धातुः उक्तः? श्वितावर्ण आदित् वर्तते। श्वित् इति अवशिष्यते। श्वित् सन् एवं खलु। ततः द्वित्वं श्वित् श्वित् स शि श्वित् स हलादिकार्यं श्वितेर्दश्च एवं खलु। आन इत्यपि भवति आनच्। श्वितेर्दश्च इत्यनेन तकारस्य दकारः शिश्विद् आन, सनः तु लुक् भवति, लोपः भवति, शिश्विदान लुक् भवति सनः। शिश्विदान विभक्तिकार्ये
कृते शिश्विदानः इति रूपं सिद्धं भवति। व्याख्याता कथयति शिश्विदानः पुण्यकर्मा चपलश्चिकुरः समौ इत्यमरः। कथयति शिश्विदानो अकृष्णकर्मेति क्वचित् पाठः। यस्य कृष्णकर्म न भवति सः शिश्विदानः नाम पुण्यकर्मा भवति। पुण्यं कर्म यस्य सः पुण्यकर्म। कथयति तथाप्येष एव अर्थः नाम तदापि पुण्यार्थः एव पुण्यकर्मार्थः एव लभ्यते इति भावः। एवं खलु इति विशिष्टः एषः प्रयोगः भवति। अग्रिमं सूत्रं पठामः। तत्र व्याख्याता इङ्गितं करोति दृन्दृजौ। मूले सूत्रं पश्यामश्चेत् व्याख्याता किं कथयति दृन्दृजौ शंसि। समग्रं सूत्रं न उक्तवान्। मूले पश्यामश्चेत् दृन्दृजौ शंसि क्षदादिभ्यः संज्ञायां चानिटौ इति पदच्छेदं सूत्रस्य आदौ जानीमः। दृन्दृजौ इति प्रथमाविभक्तेः द्विवचनान्तं पदं भवति। ततः शंसि क्षदादिभ्यः इति पञ्चम्यन्तं भवति। संज्ञायाम् इति सप्तम्यन्तं भवति। च इति अव्ययम् अनिटौ इति अपि प्रथमाद्विवचनान्तं भवति। तत्र दृञ्च तृच्च दृन्दृचौ इतरेतरयोः भवति। क्षत आदिः येषान्ते क्षदादयः शंसिश्च क्षदादयश्च शंसि क्षदादयः तेभ्यः शंसि क्षदादिभ्यः। एवं किल। सूत्रार्थः द्रष्टव्यः। व्याख्याता कथयति शंसु स्तुतौ क्षतधातुः तु सौत्रः इति कथयति। आभ्यां तृन्तृचौ क्रमात् स्तः नाम यथासङ्ख्यं शंसधातोः तृन् अपि च क्षतधातोः तृच् तौ अनिटौ इत्यर्थः। सम्यक्। तयोः अनिट्कत्वं च भवति इति भावः। नाम इडागमः प्राप्तः भवति यः आर्धातुकसेडबलाद् इत्यादिना सः न भवति इति भावः। उदाह्रियते। तत्र मूले सूत्रार्थोऽपि उक्तः अस्ति। मूलेपि उक्तः अस्ति शंसेः क्षदादिभ्यश्च क्रमात् तृन्तृचौ स्तः तौ चानिटौ शंस्ता स्तोता। तर्हि शन् धातोः त्रीणि सति शंस्त्रि शंस्तृ इति शब्दः जायते विभक्तिकार्ये कृते शंस्त्रा इति अर्थः भवति। अर्थः शंस्ता इति रूपं सिद्ध्यति। अर्थः कः स्तोता इत्यर्थः। यथा शंसु स्तुतौ इत्युक्तं खलु अतः। सम्यक्। ततः शंस्तरौ शंस्तरः नाम द्विवचनम् अपि द्विवचनस्य रूपम् अस्ति मूले तावदेव। शंस्तरौ शंस्तरः कथयति व्याख्याता अप्तरन् इति सूत्रे नप्त्रादिग्रहणं नियमार्थम् औणादिकतृन्तृजन्तानां उपधः दीर्घस्तर्हि नप्त्रादीनामेव तस्मादत्र न दीर्घ इति भावः। तच्च अस्माभिः पूर्वं शब्दाधिकारविस्तरेण पठितमस्ति। अग्रे कथयति प्रशास्तारावित्यादौ तु आदिग्रहणात् त्रिजिदीर्घो भवत्येव। इति भावः। नप्त्रादिषु पाठात् यथा नप्त्रादिषु तस्य पाठः वर्तते इति विवेकः। अग्रे कथयति क्षदिः सौत्रः धातुः मूले शकलीकरणे भक्षणे च अर्थद्वये अयं सौत्रः धातुः भवति। अनुदात्तेत् कुतः इदं सर्वमुच्यते वृक्ये चक्षदानम् इति मन्त्रात् मन्त्रे तथा प्रयोगाः दृश्यन्ते। उक्षाणं वा वेहतं वा क्षदन्ते इति ब्राह्मणाच्च ब्राह्मणग्रन्थे च तथा अर्थाः दृश्यन्ते। शकलीकरणे भक्षणे च। अग्रे क्षत्ता स्यात् व्याख्याता क्षत्तेति मूले उक्तं खलु। तर्हि अत्र धातुः कः क्षद इति उक्तः खलु तस्मात् तृच् भवति। क्षत्ता स्यात् सारथौ
द्वास्थे वैश्यायामपि शूद्रजे इति। एतावन्तः अर्थाः सन्ति अस्य। व्याख्याता कथयति नियन्ता प्राजितायन्ता सूतः क्षत्ता च सारथिः इत्यमरः इति। सूतः सारथ्यादयः, सूतः सारथी इत्यादयः च अर्थाः प्रसिद्धाः वर्तन्ते इति भावः। सम्यक् इति अयं विशेषः अत्र भवति। तृन्तृचोः तु स्वरे भेदः भवति। एवं खलु, स्वरव्यवस्था तु अग्रे पठनीया अस्ति। अग्रे कथयति तावदेव। अग्रिमं सूत्रं व्याख्याता त्यक्तवान् अस्ति। वयं पठामः। सूत्रं भवति बहुलमन्यत्रापि इति। अत्र बहुलम् इति प्रथमान्तं भवति। अन्यत्रापि, अन्यत्र इति अव्ययं भवति, अपि इति अव्ययं भवति। तृतीयवारं वयम् एतत् सूत्रं पठन्तः स्मः अत्र। परन्तु स्थलानुरोधेन, स्थलभेदेन अर्थभेदः भवति। नाम अन्येभ्यः अपि धातुभ्यः तृन् अथवा तृचिति प्रत्ययः दृश्यते इति भावः। तत्र मन् धातुः अस्ति, तस्मात् तृच प्रत्यये सति मन्ता, तृच वा तृन् वा मन्ता इति सिद्ध्यति लक्ष्यानुरोधेन। हन धातोः त्रिणि वा त्रिचि वा हन्ता इत्यादि आदि इत्यनेन लक्ष्यानुरोधेन अन्यानि अपि उदाहरणानि अत्र द्रष्टुं शक्यन्ते। समीचीनम्। अग्रिमं सूत्रं पठामः। शब्दाधिकारे अप्तृन्तृचित्यादिसूत्रपठनवेलायाम् इदं सूत्रम् अस्माभिः तत्र स्मृतमासीत्, भवन्तः स्मरेयुः कदाचित्। तत्र व्याख्याता इङ्गितं करोति नप्तृनेष्टृतोष्टृ। मूले पश्यामश्चेत् नप्तृनेष्टृतोष्टृ होतृ पोतृ भ्रातृ जामातृ मातृ दुहितृ इति एकमेव पदम् अस्मिन् सूत्रे भवति। इदं च पदं तत्र प्रथमाविभक्तेः एकवचनं भवति। समाहारद्वन्द्वः अत्र भवति इति कारणात्। सम्यक्। तत्र शब्दाः स्पष्टाः एव सन्ति। नप्तृ, नेष्टृ, त्वष्टृ, होतृ, पोतृ, भ्रातृ, जामातृ, मातृ, पितृ, दुहितृ इति एतेषां समाहारः वर्तते। व्याख्याता कथयति एते तृजन्ताः निपात्यन्ते। तृच प्रत्ययान्ताः नैव तृन् तृजन्ताः, तृन् प्रत्ययान्ताः तृच प्रत्ययान्ताश्च इमे शब्दाः निपात्यन्ते इति भावः। तर्हि किं किं निपात्यते तद्विषये विश्लेषणमत्र भविष्यति। व्याख्याता अग्रे कथयन्नस्ति नप्तृशब्दस्य व्युत्पत्तिमाह। कोऽर्थः नप्तृशब्दस्य? नपतन्ति अनेन पितरः नरके इति नप्ता कः भवति? पौत्रः दौहित्रश्च। पौत्रस्य कृते अपि नप्ता इत्युच्यते, दौहित्रस्य कृते अपि नप्ता इत्युच्यते। पुत्रस्य पुत्रः पौत्रः, दुहितुः पुत्रः दौहित्र इति भवति। तस्य कृते नप्ता इति कथयामः। नाम अत्र नरके कथं न पतन्ति नाम वार्धक्ये पश्यति सः, शुश्रूषां सेवां करोति। यद्यपि पुत्रः अपि करोति, पुत्रः कार्यान्तरे लग्नः गारहस्थ्यं पश्यन्नस्ति चेत् पौत्रः अपि पश्यति इति। नाम वृद्धवेलायां नरकयातनाम् अनारोग्यादिकारणात् न भवति सति पौत्रे सः तथा कुशलक्षेमादिकं पश्यति पितामहादीनाम् इति भावः। सम्यक्।
व्याख्याता कहते नञ् उपपदे पत्लुगतौ इत्यस्मात् तृणि नयः प्रकृतिभावः इति। एवं खलु तृन् प्रत्ययः भवति नप्ता न इति अत्र नञ् उपपदत्वात् पतुल् धातोः खलु अतः नलोपो नयः नयः प्रकृतिभावः नाम नलोपो नयः इति न भवति इति भावः। सः न तथैव तिष्ठति इति भावः। एतत् सर्वं निपातनात् सिद्ध्यति। सम्यक्। तर्हि नप्तृ अग्रिमं भवति तत्र नैव अत्रैव कथयन्नस्ति किमपि अच्छब्दलोपश्च निपात्यते। क्व आमां तत्र नप्ता इति खलु साधितं। तर्हि न पत्त धातुः पत्त इत्येतस्य अत् इत्येतस्य च लोपः भवति न पु ततः त्रिन् वा त्रिच् वा नप्तृ इति भवति इति भावः। तत्सर्वं निपातनात् सिद्ध्यति इति भावः। द्वितीयशब्दः नेष्ट्र इति श्रूयते। तत्र किं किं निपात्यमानमस्ति इति च कथयति नयतेरिति नयतेः शुगुणश्च कथयति णीयप्रापणे इत्यस्मादित्यर्थः। तर्हि शुक् गुणश्च शुक् अत्र आगमः श इति अवशिष्यते नी शु धातोः गुणः ने श तस्मात् त्रीणि वा त्रिचि वा नेष्टा एवं खलु इति इमानि रूपाणि अत्र भवन्ति। नप्ता नप्तारो नप्तारः इति पूर्वं नेष्टा नेष्टारो नेष्टारः इति च अत्र भवति। अप्तृन्त्रिच् इत्यादिना तत्र सर्वनामस्थाने परतः दीर्घः अत्र अवगन्तव्यः। अष्टाध्यायीस्थसूत्रद्वारा एवं खलु। अग्रिमः शब्दः त्वष्ट्र इति भवति अत्र उणादिसूत्रे। तत्र कथयति व्याख्या त्वष्टेत्यत्राह त्विषेरितोत्वमिति मूले उक्तं खलु। त्विषेः इतः अत्वं त्विषधातुः अस्ति खलु तदेव व्याख्याता कथयन्नस्ति। त्विषदीप्तौ इत्यस्मात् प्रत्यये नाम त्रीणि वा त्रिचि वा इकारस्य अकारः इति भावः। त्वष्ट्र त्वष्ट्र ष्टुत्वं भवति त्वष्ट्र इति शब्दः जायते। अतः प्रकृते त्वष्टा त्वष्टारौ त्वष्टारः इत्यादीनि रूपाणि भवन्ति इति भावः। होतृशब्दः अग्रे अस्ति होता इति उक्तं मूले व्याख्याता कृते होतेति हुदानादनयोः इत्यस्मात् प्रत्ययो गुण इति भावः। अतः होता होतारौ होतारः इत्यादीनि च अत्र रूपाणि अवगन्तव्यानि। पोतृशब्दः अग्रिमः अस्ति। तत्र मूले तु कथयति पोत्र ऋत्विग् भेदः नाम ऋत्विजः एव कश्चन भेदविशेषः। तत्र कथयति व्याख्याता पूयपवने इत्यस्मात् प्रत्ययः त्रिच् त्रिन्वा गुणः भवति पोता। तर्हि पोता पोतारौ पोतारः इति भवति। ततः भ्रातृशब्दः अग्रे अस्ति। भ्रातेत्यत्राह भ्राजतेरिति मूले पश्यन्तु। भ्राजतेर्जलोपश्च जलोपः भ्राता कथयति। भ्राजृदीप्तौ अस्मात् प्रत्ययः ततश्च भ्राज त्रिच् भ्राज जलोपः इत्युक्तं खलु मूले जकारस्य लोपः भवति। अतः भ्रातृ इति जायते। सम्यक्। अत्र तु भ्राता भ्रातरौ भ्रातरः। यतः अप्तृन्त्रिच इत्यादिषु तत्र तस्मिन् सूत्रे अस्य ग्रहणं नास्ति। अतः भ्राता भ्रातरौ भ्रातरः एवं खलु। उणादिना नप्त्रादीनाम् उणादिद्वारा एव सिद्धे अत्र ग्रहणं तेषाम् उपधः दीर्घः भावार्थम् इति सर्वं पूर्वं सिद्धान्तः पठितः वर्तते खलु। अतः सम्यक्।
जामाता इत्यतः आरभ्य श्वः विमर्शं करिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति च निरूण्यैर्महर्षिभिरहर्दिवन्तो स्तूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्ययात् कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्माकं क्रमे उणादिप्रकरणस्य अस्य द्वितीयस्य पादस्य षष्ठः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।